पूजा सर्वकामप्रदो भवः दीपसूर्याग्निरूपत्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भवः दीपसूर्याग्निरूपत्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भवः दीपसूर्याग्निरूपत्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भवः दीपसूर्याग्निरूपत्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भवः दीपसूर्याग्निरूपत्वं तेजसः तेज उत्तमम् गृहाणं मत्कृतां पूजा सर्वकामप्रदो भवः दीपसूर्याग्निरूपत्वं तेजसः तेज उत्तमम्